अथ चतुर्विंशः सर्गः। ततः सीताम् समस्तास्ता राक्षस्यो विकृता ननाः परुषम् परुषानर्हा मूचुस्तद्वाक्यमप्रियम्। किम् त्वमन्तःपुरे सीते सर्वभूतमनोरमे महार्हशयनोपेते न वासमनुमन्यसे। मानुषे मानुषस्यैव भार्या त्वम् बहुमन्यसे प्रत्याहर मनोरामान्नैवम् जातु भविष्यति। त्रैलोक्यवसुभोक्तारम् रावणम् राक्षसेश्वरम् भर्तारमुपसङ्गम्य विहरस्व यथा सुखम्। मानुषी मानुषम् तम् तु राममिच्छसि शोभने राज्याद् भ्रष्टमसिद्धार्थम् विक्लवन्तमनिन्दिते। राक्षसीनाम् वचः श्रुत्वा सीता पद्मनिवेक्षणा नेत्राभ्यामश्रुपूर्णाभ्याम् इदम् वचनमब्रवीत्। यदिदम् लोकविद्विष्ट मुदाहरत सङ्गताः नैतन्मनसि वाक्यम् मे किल्बिषम् प्रतितिष्ठति। न मानुषी राक्षसस्य भार्या भवितुमर्हति कामम् खादत माम् सर्वा न करिष्यामि वो वचः। दीनो वा राज्यहीनो वा यो मे भर्ता स मे गुरुः तम् नित्यमनुरक्तास्मि यथा सूर्यम् सुवर्चला। यथा शची महाभागा शक्रम् समुपतिष्ठति अरुन्धती वसिष्ठम् च रोहिणी शशिनम् यथा। लोपामुद्रा यथागस्त्यम् सुकन्या च वनम् यथा सावित्री सत्यवन्तम् च कपिलम् श्रीमती यथा। सौदासम् मदयन्तीव केशिनी सगरम् यथा नैषधम् दमयन्तीव भैमी पतिमनुव्रता। तथाहमिक्ष्वाकुवरम् रामम् पतिमनुव्रता। सीताया वचनम् श्रुत्वा राक्षस्यः क्रोधमूर्छिताः वर्त्सयन्ति स्म परुषैर्वाक्यै रावणचोदिताः। अवलीनः स निर्वाक्यो हनुमाञ्छिंशपाद्रुमे सीताम् सन्तर्जयन्तीस्ता राक्षसीरशृणोत्कपिः। तामभिक्रम्य संरब्धा वेपमानाम् समन्ततः भृशम् संलिलिहुर्दीप्तान् प्रलम्बान् दशनच्छदान्। ऊचुश्च परमक्रुद्धा प्रगृह्याशु परश्वधान् नेयमर्हति भर्तारम् रावणम् राक्षसाधिपम्। सा भर्त्स्यमाना भीमाभिः राक्षसीभिर्वराङ्गना सा बाष्पमपमार्जन्ति शिंशपातामुपागमत्। ततस्ताम् शिंशपाम् सीता राक्षसीभिः समावृता अभिगम्य विशालाक्षी तस्थौ शोकपरिप्लुता। ताम् कृशाम् दीनवदनाम् मलिनाम्बरवासिनीम् वत्सयाञ्चक्रिरे भीमा राक्षस्यस्ताः समन्ततः। ततस्तु विनता नाम राक्षसी भीमदर्शना अब्रवीत् कुपिताकारा कराला निर्णतोदरी। सीते पर्याप्तमेतावद् भर्तुः स्नेह प्रदर्शितः सर्वत्रातिकृतम् भद्रे व्यसनायोपकल्पते। परितुष्टास्मि भद्रम् ते
मानुषस्ते कृतो विधि ममापि तु वचः पथ्यम् ब्रुवन्त्याह कुरु मैथिली। रावणम् भज भर्तारम् भर्तारम् सर्वरक्षसाम् विक्रान्तमापतन्तम् च सुरेशमिव वासवम् दक्षिणम् त्यागशीलम् च सर्वस्य प्रियवादिनम् मानुषम् कृपणम् रामम् त्यक्त्वा रावणमाश्रय। दिव्याङ्गरागा वैदेहि दिव्याभरणभूषिता अद्य प्रभृति लोकानाम् सर्वेषामीश्वरी भव। अग्नेः स्वाहा यथा देवी शचीवेन्द्रस्य शोभने किं ते रामेण वैदेहि कृपणेन गतायुषा। एतदुक्तम् च मे वाक्यम् यदि त्वम् न करिष्यसि अस्मिन्मुहूर्ते सर्वास्त्वाम् भक्षयिष्यामहे वयम्। अन्या तु विकटा नाम लम्बमानपयोधरा अब्रवीत् कुपिता सीताम् मुष्टिमुद्यम्य तर्जति। बहून्यप्रतिरूपाणि वचनानि सुदुर्मते अनुक्रोशान् मृदुत्वाच्च सोढानि तव मैथिली। न च नः कुरुषे वाक्यम् हितम् कालपुरस्कृतम् आनीतासि समुद्रस्य पारमन्यैर्दुरासदम्। रावणान्तःपुरे घोरे प्रविष्टा चासि मैथिली रावणस्य गृहे रुद्धा अस्माभिस्त्वभिरक्षिता। न त्वाम् शक्तः परित्रातुमपि साक्षात् पुरन्दरः कुरुष्व हि तवादिन्या वचनम् मम मैथिली। अलमश्रुनिपातेन त्यज शोकमनर्थकम् भज प्रीतिम् प्रहर्षम् च त्यजन्ती नित्यदैन्यताम्। सीते राक्षसराजेन परिक्रीड यथा सुखम् जानीमहे यथा भीरु स्त्रीणाम् यौवनमध्रुवम्। यावन्नते व्यतिक्रामे तावद्दुःखमवाप्नुहि उद्यानानि च रम्याणि पर्वतोपवनानि च। सह राक्षसराजेन चरत्वम् मदिरे क्षणे स्त्रीसहस्राणि ते देवि वशे स्थास्यन्ति सुन्दरी। रावणम् भज भर्तारम् भर्तारम् सर्वरक्षसाम् उत्पाट्य वाते हृदयम् भक्षयिष्यामि मैथिली। यदि मे व्याहृतम् वाक्यम् न यथावत् करिष्यसि ततश्चण्डोदरी नाम राक्षसी क्रूरदर्शना। भ्रामयन्ती महच्छूलम् मिदम् वचनमब्रवीत् इमाम् हरिणसावाक्षीम् त्रासोत्कम्पपयोधराम्। रावणेन हृताम् दृष्ट्वा दौहृदो मे महानयम् यकृत्प्लीहम् महत्क्रोडम् हृदयम् च स्वबन्धनम्। गात्राण्यपि तथा शीर्षम् खादेयमिति मे मतिः ततस्तु प्रघसा नाम राक्षसी वाक्यमब्रवीत्। कण्ठमस्या नृशंसायाः पीडयाम किमास्यते निवेद्यताम् ततो राज्ञे मानुषी सा मृतेतिह। नात्र कश्चन सन्देहः खादतेति स वक्ष्यति ततस्त्वजामुखी नाम राक्षसी वाक्यमब्रवीत्। विशष्ये माम् ततः सर्वान्
समान कुरुत पिंडकान् विभजाम ततः सर्वा विवादो मे न रोचते पेयमानीयतां क्षिप्रं माल्यं च विविधं बहु ततः शूर्पणखा नाम राक्षसी वाक्यमब्रवीत् अजामुख्या यदुक्तं वै तदेव मम रोचते सुराचानीयतां क्षिप्रं सर्वशोकविनाशिनी मानुषं मांसमासाद्य नृत्यामोथ निकुम्भिलाम् एवं निर्भर्त्स्यमाना सा सीता सुरसुतोपमा राक्षसीभिर्विरूपाभिर्धैर्यमुत्सृज्य रोदिति इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे चतुर्विंशः सर्गः।